सभी को मेरा सादर जय जिनेंद्र। तो आज हम इस वीडियो के माध्यम से भक्तांबर स्तोत्र संस्कृत भाषा में पढ़ने जा रहे हैं। तो चलिए शुरू करते हैं। भक्तांबर प्रणति मौलिमणि प्रवाणा मुद्योतिकं दलित पाप तमो वितानं सम्यक् प्रणम्य जिनपादयुगं युगादा फलं वनं भविजलीपतितां जनानां। यः संस्तुता सकलवाङ्मयतत्त्वबोधा दुधूतबुद्धिपटुभिः सुरलोकनाथे स्तोत्रे जगत्त्रितचित्तहरिरुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रं। बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्यत मतिर्विगत्रपोऽहं फलं विहाय जलसंस्थितमिन्दुबिम्ब मन्याः का इच्छति जना सहसा ग्रहीतुं। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ति क्षमा सुरगुरु प्रतिमोऽपि बुद्ध्या। कल्पान्ते कालपवनोद्यतनक्रचक्रं को वा तरितुमलिमम्बुनिधिं भुजाभ्याम्। सोऽहं तथापि तव भक्तिवशान् मुनीश कर्तुं स्त्वं विगतशक्तिरपि प्रवृत्ता। प्रीत्यात्मवीर्यमविचार्य मृगी मृगेन्द्रं नावेति किं निजशिशो परिपालनार्थम्। अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान्मां। यत्कोकिलः किल मधौ मधुरं विरोति तच्चामृचारुकलिकानिकरेकहेतु। त्वत्संस्तवेन भवसन्ततिसन्निबद्धं पापं क्षणाक्षयमुपेति शरीरभाजाम्। आक्रान्तिलोकमलिनीलमशेषमाशु सूर्यांशुभिन्नमिव शार्वरमन्धकारम्। वेति नाथ तव संस्तवनं मयेद मारभ्यते तनुधियापि तव प्रभावात्। चेतो हरिष्यति सतां नलिनी दलेषु मुक्ता फलधृतिमुपेति ननुदबिन्दु। आस्तां तव स्तवनमस्त समस्त दोषं तत्सङ्ख्यतापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभेव पद्माकरेषु जलजानि विकास भाञ्जि। नात्यद्भुतं भुवनभूषणभूतनाथ भूतेर्गुणैर्भुवि भवन्तमविष्टुवन्ता। तुल्या भवन्ति भवितो ननु तेन किं वा भूत्याश्रितं ययनात्मसमं करोति। दृष्ट्वा भवन्ति मणिमेष विलोकनीयं नान्यत्र तोषमुपयाति जनस्य चक्षु। पीत्वा पया शशिकर्धुतिदुग्धसिन्धो क्षारं जलं जलनिधिरसितुं का इच्छेत्। यशान्तिरागिरुचिभिः परमाणुविश्वं निर्मापितस्त्रिभुवनेकललामभूत्। तावन्त एव खलु ते पिणवा पृथिव्यां यते समानमपरं नहि रूपमस्ति। वक्त्रं कति सुरनरोरगनेत्रहारि निशेष निर्जित जगत्तृतीयोपमानं। बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। संपूर्ण मंडल शशांक कला कलाप शुभ्रा गुणास्त्रिभुवनं तव लङ्घयन्ति ये संश्रितास्त्रिजगदीश्वरनाथमेकं तान्निवारयति सञ्चरतो यथेष्टं चित्रं किमत्र यदि तेऽत्र दिशाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गं कल्पान्तिकालमरुताचलिताचलेन किमन्दराद्रिशिखरं चलितं कदाचित् निर्धूमवर्तिरपवर्जिततैलपूरा कृत्स्नं जगत्त्रयमिदं प्रकटीकरोसि गम्यो न जातु मरुतां चलिताचलानां दीपोपरस्तमसि नाथ जगत्प्रकाशा नास्तं कदाचिदुपयासि न राहुगम्या स्पष्टीकरोसि सहसा युगपज्जगन्ति नाम्बोधरोधर निरुद्ध महाप्रभावा सूर्यातिशायि महिमासि मुनीन्द्रलोके नित्योदयं दलितमोह महान्धकारं गम्यं न राहुवदनस्य न वारिदानां विव्राजिते तव मुखाब्जमनल्पकान्ति विद्योतय जगत्पूर्वशशाङ्कबिम्बं किं शर्वरीसु शशिनानि विवस्वता वा युष्मन्मुखेन्दुदलिते सुतमासुनाथ निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरेर्जलभारनम्रे ज्ञानं यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु तेजो महामणिषु याति यथा महत्त्वं नैवं तु काचित् शकले किरणाकुलेऽपि मन्ये वरं हरिहरादय एव द्रष्टा द्रष्टेषु येषु हृदयं त्वयितोऽस्मीति किं वीक्षितेन भविता भुवि येन नान्या कश्चिन्मनोहरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासुतं तदुपमं जननी प्रसूता सर्वादिशो ददति भानि सहस्ररश्मिं प्राचीव दिग्जनयति स्फुरदंशुजालं त्वमामनन्ति मुनिः परमं पुमांसमादित्यवर्णममलं तमसा पुरस्तात् त्वमेव सम्यगुपलभ्य जयन्ति मृत्युं नान्या शिवा शिवपदस्य मुनीन्द्रपन्था त्वमव्यं विभुमचिन्त्यमसङ्ख्यमाध्यं ब्रह्माण्डमीश्वरमनन्तमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्ता बुधस्त्वमेव विबुधार्चितबुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रय शङ्करत्वात् धातासि धीर शिवमार्गविधिर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि तुभ्यं नमस्त्रिभुवनार्तिहराय नाथ तुभ्यं नमाचितितलामलभूषणाय तुभ्यं नमस्त्रिजगता परमेश्वराय तुभ्यं नमो जिनभवोदधिशोषणाय विस्मयत्र यदि नाम गुणैर्शेषिस्त्वं संश्रितो निर्वकाशतया मुनीश तुषीरूपात् विविधाश्रय गर्वे स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि। उचिरशोकतरुसंश्रितमुन्मयूख मा भाति रूपममलं भवतो नितान्तं स्पष्टोल्लसत्किरणमस्ततमो वितानं बिम्बं प्रवीरिव पयोधर पार्श्ववर्ति। सिंहासने मणिमयूख शिखा विचित्रे विभ्राजते तव वपु कनिकावदातं बिम्बं वियद् विलसिदंशुलतावितानं तुङ्गोदयात्रिशिरसीव सहस्ररश्मि। कुन्दावदात् चल चामर चारुशोभं विभ्राजते तव वपु कलधौतिकान्तं उदशशाङ्क शुचि निर्झर भारिधार मुचेस्तटं सुरगिरिरिव शातिकोम्भं छत्रत्रयं तव विभाति शशाङ्ककान्त मुचे स्थितं स्थगित भानुकर प्रतापं मुक्ताफलप्रकरजाल बिभ्रद्शोभं प्रख्यापयत्रिजगता परमेश्वरत्वं गम्भीरताररविपूरित दिग्विभागस्त्रिलोक्यलोक शुभ संगम भूति दक्षा सधर्म राज जय घोषण घोषिकासन खेदुन्दुभिध्वरनति ते यशसा प्रभादि। मन्दार सुन्दर नमेरु सुपारिजात सन्तानिकादिकुसुमोत्कर वृष्टिरुद्धा गन्धोध बिन्दु शोभे मन्द मरुत्प्रपाता दिव्याधिवा पतति ते वचसां ततिर्वा प्रभावले भूरि विवाभिवोस्ते लोकत्रये धुतिमतां धुतिमा क्षिपन्ति प्रोददिवाकर निरन्तर भूरि संख्या दीप्त्या जयत्यपि नशामपि सोम सौम्यां। स्वर्गापवर्ग गम मार्ग विमार्गणेष्ठा सधर्म तत्त्व कथनेक पटुस्त्रिलोक्या तीर्थनिर्भवति ते विशदार्थ सर्व भाषा स्वभाव परिणाम गुणे प्रयोज्या। उन्निद्रहेम नव पंकज पुंज कांति पर्युल्लसन नख मयूख शिखा विरामौ पादौ पदानि तव यत्र जिनेन्द्र दत्ता पद्मानि तत्र विबुधा परिकल्पयन्ति। इत्थं यथा तव विभूतिरवुचिनेन्द्र धर्मोपदेशन विधौ न तथा परस्य यादृक् कृता प्रहतान्धिकारा तादृक् कुतो ग्रहगणस्य विकासिनोऽपि। च्युतन्मदाविल विलोल कपोल मूल मत भ्रमद भ्रमरनाद विवृद्ध कोपम् ऐरावतावमिव मुदते मापितन्तं दृष्ट्वा भयं भवति नो भवदाश्रितानां। भिन्नेव कुम्भकलदुज्ज्वल शोणितात् मुक्ताफलप्रकरभूषित भूमिभागा वध क्रमाक्रमे गतं हरिणाधिपोऽपि नाक्रामति क्रमयुगाचल संश्रितं ते कल्पान्ते काले पवनोदत भैनिकल्पं दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्ग। लिङ्गं विश्वं जिगत्सु मे विसम्मुखमापतन्तं तन्नाम कीर्तन जलं शमयत्यशेषं रक्तेक्षणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणिमुत्फणिमापतन्तम् आक्रामति क्रमयुगेण निरस्तशङ्कस्त्वन्नाम नागदमनी हृदयस्य पुंसा फल्गत्तुरङ्गे गजगर्जित भीमनाद माजौवलं वलवतामपि भूपतीनाम् उदयदिवाकरमयूखशिखापवेद त्वत्कीर्तनात्यतमेवाशु विधामुपीति कुन्ताग्रभिन्ने गजशोणितवारिवाहा वेगावतारतरणातुर्योध भीमे युधि जयं विजित दुर्जय जय पक्षास्त्वत्पाद पङ्कजवनाश्रणो लभन्ते अम्भोनिधौ क्षोभित भीषण नक्रचक्र पाठीन पीठ वैदोल्वण बाढवाग्नौ रङ्गतरङ्ग शिखर स्थित यान पात्रास्त्रसंभ्याय भवता स्मरणात् भजन्ति उद्भूत भीषण जलोदर भार भोग्ना शोचां दशामुपगताश्च्युत जीविताशा त्वत्पाद पङ्कज रजोऽमृत दीग्ध देहा मर्त्या भवन्ति मकरध्वज तुल्यरूपा आपादकण्ठमुरुशृङ्खलवेष्टिताङ्गा गडं बृहन्निगटकोटिनिघ्रष्टजङ्गा त्वन्नाम मन्त्रमनिशं मनुजा स्मरन्ता सदा स्वयं विगतबन्धभया भवन्ति मत्तद्वीपेन्द्र मृगराज दवानलाहि संग्राम वारिधि महोदर वन्दनोत्थं तस्याशु नाशमुपयाति भयं वियेव यस्तावकं स्त्वमिमं मतिमान् धीते स्तोत्रसृजं तव जिनेन्द्र गुणे निबद्धां भक्त्या मया विविधवर्ण विचित्र पुष्पां धते जनो यये कण्ठगतामजस्रं तम्मानतुङ्गमविशासमुपेति लक्ष्मी तम्मानतुङ्गमविशासमुपेति लक्ष्मी तम्मानतुङ्गमविशासमुपेति लक्ष्मी। अगर आप लोगों को मेरा ये वीडियो पसंद आया हो तो प्लीज़ इसे लाइक करें, शेयर करें और सब्सक्राइब करें। जय जिनेन्द्र।